यः प्राणतो निमिषतो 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 महित्वैक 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 यः प्राणतो निमिषतो महित्वैक यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव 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 यः प्राणतो निमिषतो महित्वैक यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव इद्राजा जगतो बभूव यः प्राणतो निमिषतो महित्वैक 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 इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः य ईशे अस्य द्विपदश्चतुष्पद य ईशे अस्य द्विपदश्चतुष्पदः य ईशे अस्य द्विपदश्चतुष्पद कस्मै देवाय हविषा विधेम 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 तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य
द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिव सङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु य आत्मदा बलदा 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 यस्य विश्व यस्य विश्व यस्य विश्व यस्य विश्व यस्य विश्व यस्य विश्व य आत्मदा बलदा यस्य विश्व य आत्मदा बलदा यस्य विश्व उपासते प्रशिशै उपासते प्रशिशै उपासते प्रशिशै यस्य देवाः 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 य आत्मदा बलदा यस्य विश्व उपासते प्रशिशै यस्य देवाः य आत्मदा बलदा यस्य विश्व य आत्मदा बलदा यस्य विश्व उपासते प्रशिशै यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशै यस्य देवाः
या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः या आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य छायामृतं यस्य छायामृतं यस्य छायामृतं यस्य छायामृतं यस्य छायामृतं यस्य मृत्युः यस्य मृत्युः यस्य मृत्युः यस्य मृत्युः यस्य मृत्युः यस्य मृत्युः कस्मै देवाय हविषा विधेम कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय
हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ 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 यो अप्सु यो ओषधीषु यो अप्सुय ओषधीषु यो अप्सु यो ओषधीषु यो अप्सुय ओषधीषु यो अप्सु यो ओषधीषु यो अप्सुय ओषधीषु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवन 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 विवेश तस्मै विवेश तस्मै विवेश तस्मै विवेश तस्मै विवेश तस्मै विवेश तस्मै यो रुद्रो विश्वाभुवन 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 विवेश तस्मै यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वाभुवन विवेश तस्मै यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवन विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु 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 यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वाभुवन विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवन विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु
अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशै यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु
यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत् सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथे सुधीराः यदपूर्वं यक्षमन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासो यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु शुशारविरष्टानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान् प्रविष्टे यदचरै यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचस्तामयजो पुंसि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह यस्मिकश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं दृशतगुं सुवीर्यै यज्ञस्य गृह्यन्नवनावमाय्यम् दश पञ्च त्रिगुंशते यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तश्च तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च नैर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु
परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिव संकल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिव संकल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणतः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिव संकल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिव संकल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिव संकल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिव संकल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिव संकल्पमस्तु चतुरो वेदानधीर सर्वशास्त्रमयो विदुः इतिहासपुराणानि तन्मे मनः शिव संकल्पमस्तु मानो महान्तमुदमानो अर्भकं मान उक्खन्दमुदमान उक्षितम् मानो वदीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषस्तन्मे मनः शिव संकल्पमस्तु मानस्तोके दनये मान आयुषि मानो गोषुमानो अष्टेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिव संकल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतौ विरूपाक्षौ विश्वरूपाय वै नमो नमस्तन्मे मनः शिव संकल्पमस्तु कद्रुद्राय प्रचेतसे मेढुष्टमाय तव्यसे वोचे मशन्तमगुं हृदे सर्वो हेष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव संकल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषे मदः सुरुचो वेन आवह स बुद्ध्या उपमास्य विष्टा सतश्च योनिमसतश्च विवस्तन्मे मनः शिव संकल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव संकल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्यु कस्मै देवाय हविषा विधेम तन्मे मनः शिव संकल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव संकल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव संकल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संमितं मनः सञ्चरन्ति तन्मे मनः शिव संकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विततेषु धीराः यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिव संकल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव संकल्पमस्तु तुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्
हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा यस्मिग्गश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीर्यै यज्ञस्य गुह्यन्नवनावमाय्यम् दश पञ्चत्रिगुंशतं यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदौ विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगत्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च निर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतगुं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयो विदुः इतिहासपुराणानि तन्मे मनः शिवसङ्कल्पमस्तु मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदेः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु
मानस्तु केतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्दो नमसा विधेमते तन्मे मनः शिव सङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्ण पिङ्गलम् ऊर्ध्वरेतौ विरूपाक्षौ विश्वरूपाय वै नमो नमस्तन्मे मनः शिव सङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीढुष्टमाय तव्यसे ओचेमशन्तमगुं हृदे सद्वोहेश रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव सङ्कल्पमस्तु ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्टा सतश्च यो निमसतश्च विवस्तन्मे मनः शिव सङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशै यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिव सङ्कल्पमस्तु यो रुद्रो अग्नो यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव सङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत् संवितं मनः सञ्चरन्ति तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदतेषु धीराः यदपूर्वै यक्षमन्तं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव सङ्कल्पमस्तु तुषारधिरश्वानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान् प्रविष्टै यदचरै यविष्ठन् तन्मे मनः शिव सङ्कल्पमस्तु यस्मिन् ऋचः सामयजुगुंसि यस्मिन् प्रतिष्ठा रशनाभाविभाराः यस्मिज्जश्चित्तकं सर्वमोतं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतकं सुवीर्यै यज्ञस्य गुह्यन्नवनावमायेयम् दश पञ्चत्रिपुंशतं यत्पठन् तन्मे मनः शिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिव सङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिव सङ्कल्पमस्तु ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत्
सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च निर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमन्द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानदीर सर्वशास्त्रमयं विदुः इतिहासपुराणानि तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुत मानो अर्भकं मान अक्षन्तमुत मान अक्षितम् मानो वदिः पितरं मोद मातरं प्रियामानस्तनुवो रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो बधिर्हविष्मन्दो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतो विरूपाक्षो विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मेढुष्टमाय तव्यसे वोचे मशन्तमगुं हृदे सर्वोहेश रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह सपुत्न्या उपमा अस्य विष्टा सतश्च योनिमसतश्च विभस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव यैषे अस्य द्विपदश्च दुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु
यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव सङ्कल्पमस्तु